अथ पुरुषसूक्तम् हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुंश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदेत् पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्मात् विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमा शरद्धविः सप्तास्यासन् परिधय त्रिसप्तसमिधः कृताः देवा यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन्न पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च तस्मात् यज्ञात् सर्वहुतः समृद्धं पुरुषराज्यं पशुंस्ताङ्गुश्चक्रे वायव्यान आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः रुचस्सामानि जग्निरे छन्दाङ्गुसि जग्निरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो जग्निरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः वद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्ण तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवन्यदास्ते धाता पुरस्तादमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ सहनावतु सहनौ पुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः।